श्री आञ्जनीय अष्टोत्तर ॐ आञ्जनेयाय नमः ॐ महावीराय नमः ॐ हनुमतये नमः ॐ मारुतात्मजाय नमः ॐ तत्मज्ञानप्रदाय नमः ॐ सीतादेवीमुद्रप्रदायकाय नमः ॐ अशोकवनिकाच्छेत्रे नमः ॐ सर्वमायविभञ्जनाय नमः ॐ सर्वबन्धविमोक्त्रे नमः ॐ रक्षो विध्वंसकराय नमः ॐ परविद्यापराहराय नमः ॐ परशौर्यविनाशकाय नमः परमन्त्रनिकर्त्रे नमः ॐ परयन्त्रप्रभेदकाय नमः ॐ सर्वग्रहनाशिने नमः ॐ भीमसेनासहायकृते नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातद्रुमूलस्थाय नमः ॐ सर्वमन्त्रस्वरूपवते नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वयन्त्रात्मकाय नमः ॐ कपिशाय नमः ॐ महाकाय नमः ॐ सर्वरोगहराय नमः ॐ प्रभवे नमः ॐ बलसिद्धिदायकाय नमः ॐ सर्वविद्यासम्पत्राय नमः ॐ कपिसेनानायकाय नमः ॐ भविष्यत्सन्नारकाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीर्तिमते नमः ॐ गन्धर्वविद्यात्मतत्त्वज्ञाय नमः ॐ महाबलपराक्रमाय नमः ॐ काराग्रमविमोक्त्रे नमः ॐ शृङ्खलाभन्धविमोचकाय नमः ॐ सागरोत्तराय नमः ॐ प्राज्ञाय नमः ॐ रामदूताय नमः ॐ प्रजापतये नमः ॐ वानराय नमः ॐ केसरीपुत्राय नमः ॐ सीताशोकनिवारणाय नमः ॐ अञ्जनागर्भसम्भूताय नमः ॐ बालाकर्षसदर्शनाय नमः ॐ विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणधात्रे नमः ॐ वज्रकायाय नमः ॐ महादित्यये नमः ॐ चिरञ्जीविने नमः ॐ रामभक्ताय नमः ॐ दैत्यकार्यविगताय नमः ॐ अक्षहन्त्रे नमः ॐ काञ्चनाभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महातपसे नमः ॐ लङ्किनीभञ्जनाय नमः ॐ श्रीमते नमः ॐ सिन्हिकाप्राणभञ्जनाय नमः ॐ गन्धमानशैलस्थाय नमः ॐ लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ शूराय नमः ॐ दैत्यकुलाकुलान्तकाय नमः ॐ सुराचिताय नमः ॐ महातेजसे नमः ॐ रामचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः ॐ पिङ्गलाक्षाय नमः ॐ वार्धिमैनाकपूजिताय नमः ॐ कबलीकृतमार्ताण्डमण्डलाय नमः ॐ विजितेन्द्रियाय नमः ॐ रामसुग्रीवसन्धात्रे नमः ॐ महिरावणमर्दनाय नमः ॐ स्फटिकाभाय नमः ॐ वागीशाय नमः ॐ नव्यवाकृतिपण्डिताय नमः ॐ चतुर्बाहुवे नमः ॐ धीनबन्धवे नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवनग्राहे नमः ॐ शुचये नमः ॐ वाग्मिने नमः ॐ दृढवक्त्राय नमः ॐ कालनेमिप्रवर्तनाय नमः ॐ हरिमुकुटमर्कटाय नमः ॐ दान्ताय नमः ॐ शान्ताय नमः ॐ प्रसन्नात्मने नमः ॐ शतकण्ठमदापहते नमः ॐ योगिने नमः ॐ रामकथालोलाय नमः ॐ सीतान्वेषणपण्डिताय नमः ॐ वज्रधंष्ट्राय नमः ॐ वज्रनखाय नमः ॐ रुद्रवीर्यसमुद्भवाय नमः ॐ शरपञ्जरभेदकाय नमः ॐ दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जाम्भवतीवर्धनाय नमः ॐ सीतासमेत श्रीरामपादसेवादुरुन्धराय नमः ಶ್ರೀ ಆಂಜನೇಯ ಅಷ್ಟೋತ್ತರ ಸಂಪೂರ್ಣ ಸರ್ವೇ ಜನ ಸುಖಿೋ